गणपतये नमः श्रीगणेशस्तोत्रं नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः चराचरमयायैव चराचरविवर्जित योगशान्तिप्रदात्रे ते सदा योगीस्वरूपिणे अनादये गणे केशायादिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः विनायकाय सर्वेषां नायकाय विशेषतः ढुण्डिराजाय भक्तिशाय नमो नमः सृष्टिकर्त्रे सृष्टिहर्ते पालकाय नमो नमः त्रिविर्हीनाय देवेश गुणेशाय नमो नमः कर्मणां फलदात्रे च कर्मणां चालकायते ते कर्माकर्मादिहीनाय लम्बोदर नमोऽस्तु ते योगेशाय च योगीभ्यो योगदाय गजानन सदा शान्तिघनायैव ब्रह्मभूताय ते नमः किं स्तौमि गणनाथं त्वां सदां ब्रह्मपतिं प्रभो अतश्च प्रणमामि त्वां तेन तुष्टो प्रभो धन्याहं कृतकृत्याहं क्रुत सफलो मे भवो भवत् धन्यो मे नाथ यया दुष्टो गजाननः